वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः अथ श्रीमद्भगवद्गीता प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामगा पाण्डवाश्चैव किमकुर्वद सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वजनमब्रवीद् पश्यै तां पाण्डुपुत्राणाम् आचार्यमहदीं च मों व्यूढां ध्रुपदपुत्रेण तव शिष्येण धीमता अत्र शोरामहे हेमार्जुनसमायुधी युयुधानो विराडश्च ध्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् उरुजित्कुन्दिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्दः उत्तमौजाश्च वीर्यवान् सौपद्रोद्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान् मम सैन्यस्य संज्ञातं तान् 브ేవేమితే భవన్ భీష్మశ్చ కర్నశ్చ కృపశ్చ సమదింజయః అశ్థథామవే కర్నశ్చ సౌమదత్తిస్త దైవజః అన్యే చ బహవశ్శోరా मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्मागं बलं भीष्माभिरक्षितं पर्याप्तं तिदमे भलं भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भी भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्ध सिंहनादं विनद्योचैः शङ्घं दत्मौ प्रदापवान् तदशङ्खाश्च वेर्यश्च पणवानगगोमुखाः सहसैवाप्यहन्यन्त सशब्दस्तु मुलोभवद् तदश्चेतैर्हैर्युक्ते महदिस्यन्दनिस्थितौ माधवपाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मधुः पाञ्चजन्यं हृषिकेशं देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्खम् भीमकर्मामृगोदरः आनन्दविजयं राजा कुन्दीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पगौ काश्यश्च परमेश्वासाः शिखण्डी च महारथः दृष्टद्युम्न्यो विराडश्च सात्यकीश्चापराजितः ध्रुपदो द्रौपदेयश्च सर्वशप्रथिविपदे सौभद्रश्च महाबहुः शङ्घादमुपृदक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयद् नभश्च पृथिवीं चैव तुमुलोव्यनुनादयन् अधव्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कविद्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यमपाण्डवः हृषि केशं तदा वाक्यम् इदमाहमहीपदे अर्जुन उवाजा सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युदा यावदेतान्निरीक्षेऽहम् योधुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ये एदेत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर् युद्धे प्रियजिगीर्षवः सञ्जय उवाच एवमुक्तो हृषिकेशः गुढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखदः सर्वेषां च महीक्षिता उवाच पार्थ पश्ये तान् समवेदान् कुरुनिधि पश्य स्थितान् पार्थः पितृन्नदपिता महान् आचार्यान् मातुलान् भ्रातृ पुत्रान् पौत्रान् सखींस्तदा शुशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्देयः सर्वान् बन्धोनवस्थितान् कृपया परयाविष्टः विषीदन्निदमप्रवीद अर्जुन उवाच दृष्टेमं सुजनं कृष्णा युयुल्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गान्धीवंस्रंसदेहस्ताद् ैव परिदह्यते न च शक्नोम्यवस्तादुं भ्रमतिव च मे मनः निमित्तानि च पश्यामि केशवा न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगजीवितेन वा येषामर्थे काङ्क्षिदं नः राज्यं भोगासुखानि च त प्राणास्त्यक्त्वादनानि च आचार्यापितरपुत्राः सदैव च पितामहः मातुला शुशुरा पौत्राः श्यालासम्बन्धिनस्तदा एदान्यहन्तुमिच्छामि मधुसूदना अपित्रैलोग्यराज्यस्य हेदो किं नु महीकृते निहत्यदार्तराष्ट्रान्नः का प्रीदि स्याजनार्दना पापमेवाश्रयेदस्मान् हत्तु हितानातदायिनः तस्मानार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वभावान् स्वजनं हि कथं हत्वा सुखिनश्याममाधवा यद्यप्येदे पश्यन्ति लोभोपहदचेदसः कुलक्षयकृतं दोषं मित्रद्रोहेजपादकं कथं न ज्ञेयमस्माभिः पापादस्मानिवर्तितुं कुलक्षयकृतं दोषं प्रभश्यतिर्जनातना कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युदा अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवार्ष्णेया जायते वर्णसङ्गरः सङ्गरो नरगायैव कुलज्ञानां कुलस्य च पतन्ति पितरोह्येषां लुप्तपिण्ढोदक्रियाः दोषैरेदैकुलज्ञानां वर्णसङ्करकारकैः उत्स्याद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दना नरगे नियतं वासः भवतीत्यनुशुश्रुमा अहो भदमहत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं यदि मामप्रदीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्योः तन्मे क्षेमतरं भवेद् सञ्जय उवाच एवमुक्त्वार्जुनसङ्ख्ये रथोबस्त उपाविशद् विसृज्य सशरं चापं शोकसंविज्ञमानसः ॐ तत्सद्दि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम Hey there, subscribe to my channel and also press this bell icon.